अष्टोत्तरशतनामावलिस्तोत्रम्। सूर्योऽयमाभगसत्त्वष्टा पुरसारकः सविता रविः गभस्तिमानजः कालो मृत्युधाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वयुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विश्वस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैधुतो जाठरश्चाग्निरौन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च छपायामस्तया क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणसागरोषुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वहिनी सर्वलोकनमस्कृतः अनन्तकपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरी धूर्मकेतु रादिदेवो अदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। सूर्योऽयमाभगसत्त्वष्टा पुरसारकः सविता रविः गभस्तिमानजः कालो मृत्युधाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वयुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विश्वस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैधुतो जाठरश्चाग्निरौन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च छपायामस्तया क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणसागरोषुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वहिनी सर्वलोकनमस्कृतः अनन्तकपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरी धूर्मकेतु। रादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। सूर्योऽयमा भगसत्त्वष्टा पुरुषारकः सविता रविः। गभस्तिमानजः कालो मृत्युधाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वयुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विश्वस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैधुतो जाठरश्चाग्निरौन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तया क्षणः। संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणसागरोषुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वहिनी सर्वलोकनमस्कृतः। अनन्तकपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। धन्वन्तरी धूर्मकेतु रादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। सूर्योऽयमा भगसत्त्वष्टा पुरुषारकः सविता रविः। गभस्तिमानजः कालो मृत्युधाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वयुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विश्वस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैधुतो जाठरश्चाग्निरौन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तया क्षणः। संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणसागरोषुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वहिनी सर्वलोकनमस्कृतः। अनन्तकपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। धन्वन्तरी धूर्मकेतुरादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। सूर्योऽयमा भगसत्त्वष्टा पुरसारकः सविता रविः। गभस्तिमानजः कालो मृत्युधाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वयुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विश्वस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैधुतो जाठरश्चाग्निरौन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तया क्षणः। संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणसागरोषुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वहिनी सर्वलोकनमस्कृतः। अनन्तकपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। धन्वन्तरी धूर्मकेतुरादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। सूर्योऽयमा भगसत्त्वष्टा पुरसारकः सविता रविः। गभस्तिमानजः कालो मृत्युधाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वयुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विश्वस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैधुतो जाठरश्चाग्निरौन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तया क्षणः। संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणसागरोषुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वहिनी सर्वलोकनमस्कृतः। अनन्तकपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। धन्वन्तरी धूर्मकेतुरादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। सूर्योऽयमा भगसत्त्वष्टा पुरसारकः सविता रविः। गभस्तिमानजः कालो मृत्युधाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वयुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विश्वस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैधुतो जाठरश्चाग्निरौन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तया क्षणः। संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणसागरोषुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वहिनी सर्वलोकनमस्कृतः। अनन्तकपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। धन्वन्तरी धूर्मकेतुरादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। सूर्योऽयमा भगसत्त्वष्टा पुरसारकः सविता रविः। गभस्तिमानजः कालो मृत्युधाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वयुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विश्वस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैधुतो जाठरश्चाग्निरौन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तया क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणसागरोषुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वहिनी सर्वलोकनमस्कृतः। अनन्तकपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। धन्वन्तरी धूर्मकेतु रादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। सूर्योऽयमा भगसत्त्वष्टा पुरसारकः सविता रविः। गभस्तिमानजः कालो मृत्युधाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वयुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विश्वस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैधुतो जाठरश्चाग्निरौन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तया क्षणः। संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणसागरोषुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वहिनी सर्वलोकनमस्कृतः। अनन्तकपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। धन्वन्तरी धूर्मकेतु रादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। सूर्योऽयमा भगसत्त्वष्टा पुरसारकः सविता रविः। गभस्तिमानजः कालो मृत्युधाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वयुश्च परायणं। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विश्वस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैधुतो जाठरश्चाग्निरौन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तया क्षणः। संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणसागरोषुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वहिनी सर्वलोकनमस्कृतः। अनन्तकपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। धन्वन्तरी धूर्मकेतु रादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। सूर्योऽयमा भगसत्त्वष्टा पुरसारकः सविता रविः। गभस्तिमानजः कालो मृत्युधाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वयुश्च परायणं। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विश्वस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः। वैधुतो जाठरश्चाग्निरौन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं तत्र द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च छपायामस्तया क्षणः। संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणसागरोषुश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वहिनी सर्वलोकनमस्कृतः। अनन्तकपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। धन्वन्तरी धूर्मकेतुरादिदेवो अदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा।